प्रिय विद्यार्थिनः, संस्कृतकक्षायां भवतां हार्दं स्वागतमस्ति। अद्य वयं यणसन्धिः इति विषयं पठिष्यामः। यणसन्धिः समानः स्वरः किम्? असमानः स्वरः किम्? अकारस्य समान स्वरौ अ, आ। अकारस्य असमान स्वराः इ, ई, उ, ऊ, ऋ, री, ए, ऐ, ओ, औ। समान स्वराः, असमान स्वराः। इ इत्यस्य समान स्वराः इ, ई। ई इत्यस्य असमान स्वराः अ, आ, उ, ऊ, ऋ, री, ए, ऐ, ओ, औ। उ इत्यस्य समान स्वराः उ, ऊ। असमान स्वराः अ, आ, इ, ई, ऋ, री, ए, ऐ, ओ, औ। ऋ इत्यस्य समान स्वराः ऋ, री। असमान स्वराः अ, आ, इ, ई, उ, ऊ, ए, ऐ, ओ, औ। यदि इकारात् अग्रे असमानः स्वरः भवति तर्हि इकारस्य स्थाने यकारः भवति तथा सः असमानः स्वरः यकारेण सह मिलति। यथा इ धन अ। इ इत्यस्य अग्रे असमान स्वरः अस्ति, अतः इ स्थाने य भवति। तथा असमान स्वरः अत्र अ अस्ति, यकारेण सह अ मिलति, अतः य। अस्य उदाहरणः यदि धन अपि। यदि अन्तिमवर्णः इ, अपि प्रथमः वर्णः अ। अग्रे पश्यामः। इ धन ए। इ अग्रे असमान स्वरः ए अस्ति, अतः इ स्थाने य भवति। तथा असमान स्वरः ए यकारेण सह मिलति, तथा सन्धिस्वरः ये। अस्य उदाहरणं प्रतिधन एकम्। इ धन आ। इ इत्यस्य अग्रे आ भिन्नः स्वरः अस्ति, असमान स्वरः अस्ति आ, अतः इ स्थाने य भवति। तथा असमान स्वरः यकारेण सह मिलति, अतः सन्धिस्वरः या। अस्य उदाहरणं देवी धन आगताः। यदि धन अपि। यदि अन्तिम वर्णः इ, अपि प्रथमः वर्णः अ। यद य, इ स्थाने य भवति, यतोहि इ अग्रे अ असमान स्वरः अस्ति, अतः इ स्थाने य भवति। यद य धन अपि। य इत्यस्य यकारेण सह
अपि इत्यस्य अ मिलति, अतः य। यद यपि मेलनेन यद्यपि। प्रतिधन एकम। प्रति अत्र अंतिम स्वरः इ, एकम प्रथमः स्वरः ए। इ इत्यस्य अग्रे असमान स्वरः ए अस्ति, अतः इ स्थाने य भवति, तथा यकारेण सह ए मिलति, तथा शब्दरूपं भवति प्रत्येकम्। अग्रे अस्ति देवी धन आगता। देवी अंतिम वर्णः इ, आगता प्रथमः स्वरः आ। इ इत्यस्मिन् अग्रे भिन्नः स्वरः आ अस्ति, अतः इ स्थाने य, तथा शब्दरूपं भवति देव या गता, दिव्या गता। प्रतिधन आगमनम। प्रति अंतिम वर्णः इ, आगमनम प्रथमः वर्णः आ अस्ति। इ स्थाने अत्र य भवति, तथा यकारेण सह आ मिलति, तथा शब्दरूपं भवति प्रत्यागमनम्। अस्ति धन अत्र। अस्ति अंतिम वर्णः इ, अत्रः प्रथमः स्वरः अ अस्ति, अतः अस्त्यत्र। अत्र शब्दरूपं भवति इति धन अपि, इत्यपि। इति अंतिम वर्णः इ, अपि हि प्रथमः वर्णः अ। इति इ स्थाने य भवति, अतः इत्यपि। महती धन एषणा। महती अंतिम वर्णः इ अस्ति, भिन्नः स्वरः असमान स्वरः ए अस्ति अग्रे, अतः इ स्थाने य यण् भवति, अतः महत्येषणा। इति धन आदि। इति अंतिम वर्णः इ, आदि प्रथमः वर्णः आ। इति अंतिम वर्ण इ अस्ति। इ इत्यस्य अग्रे भिन्नः स्वरः आ अस्ति, अतः इ स्थाने य, तथा शब्दरूपम् इत्यादि। सुधी धन उपास्यः। सुधी अंतिम वर्णः इ। इ इत्यस्य अग्रे भिन्नः स्वरः उ अस्ति, अतः इ स्थाने य, सुध य उपास्यः मेलनेन शुद्ध्युपास्यः। सखी धन उक्तम। सखी अंतिम वर्णः इ अस्ति, अग्रे असमानः स्वरः अस्ति उ, अतः इ स्थाने य भवति, तथा यकारेण सह उ मिलति, तथा शब्दरूपं सख्युक्तम्। अग्रे अस्ति अति धन अधिकम। अति अंतिम वर्णः इ। इ स्थाने य भवति, यतो हि अग्रे अ असमान स्वरः अस्ति, अतः शब्दरूपम् अत्यधिकम्। इति धन उक्त्वा। इति अंतिम वर्णः इ, उक्त्वा प्रथमः वर्णः उ। इ इत्यस्य अग्रे भिन्नः स्वरः उ अस्ति, अतः इ स्थाने य भवति, तथा शब्दरूपम् इत्युक्त्वा। हि धन अनन्ताः। हि अंतिम वर्णः इ, अनन्ताः प्रथमः वर्णः अ। इ इत्यस्य अग्रे भिन्नः स्वरः असमान स्वरः अ अस्ति, अतः इ स्थाने य यण् भवति, अतः
शब्दरूपं भवति ह्यनन्ताः। यदि उकारात् अनन्तरम् अस्मानः स्वरः भवति तर्हि उकारस्य स्थाने वकारः भवति तथा सः अस्मानः स्वरः वकारेण सह मिलति। यथा उ धन अ उ इत्यस्य अग्रे अ अस्मानः स्वरः अस्ति अतः उ स्थाने व भवति तथा सः अस्मानः स्वरः वकारेण सह मिलति अतः सन्धिस्वरः व भवति। अस्य उदाहरणमस्ति मधुधन अरि। अग्रे उ धन ई उ इत्यस्य अग्रे ई भिन्नः स्वरः अस्ति अतः उ इत्यस्य स्थाने व भवति तथा इ अस्मानस्वरः वकारेण सह मिलति तथा सन्धिस्वरः वि भवति। अस्य उदाहरणमस्ति यातुधन इति। उ धन आ उ अनन्तरं भिन्नः स्वरः अस्ति आ अतः वा सन्धिस्वरः भवति। सुधन आगतम् अस्य उदाहरणम् अस्ति। मधुधन अरि। पुनः पश्यामः। मधु अन्तिमवर्णः उ अरि प्रथमः वर्णः अ। उ अस्य अग्रे अभिन्नः अस्मानः स्वरः आगच्छति अतः उ इत्यस्मिन् स्थाने व भवति तथा अस्मानस्वरः अ वकारेण सह मिलति तथा मध व रि मेलनेन मध्वरि शब्दरूपं भवति। यातुधन इति। यातु अन्तिमवर्णः उ इति प्रथमः वर्णः इ। उ अस्य अग्रे इ भिन्नस्वरः अस्ति अतः उ इत्यस्मिन् स्थाने व भवति। वधन इ वि भवति तथा शब्दरूपं भवति यात वि ति मेलनेन यत्विति। सुधन आगतम्। सु अन्तिमवर्णः उ तथा आगतम् प्रथमः वर्णः आ। उ इत्यस्मिन् अग्रे भिन्नः स्वरः आ आगच्छति अतः उ स्थाने व भवति तथा शब्दरूपं भवति स्वागतम्। गुरु धन आदेशः। गुरु अन्तिमवर्णः उ आदेशः प्रथमः वर्णः आ अस्ति। उ अस्य अग्रे भिन्नः स्वरः अस्ति आ अतः उ स्थाने व भवति अतः गुरुवादेशः शब्दरूपं भवति। पचतु धन ओदनम्। पचतु अन्तिमवर्णः उ। ओदनम् प्रथमः वर्णः प्रथमः स्वरः ओ। उ स्थाने व भवति तथा वकारेण सह ओ मिलति तथा शब्दरूपं भवति पचतोदनम्। अग्रे अस्ति गच्छतु धन एकः। गच्छतु अन्तिमस्वरः उ। उ अस्य अग्रे ए भिन्नः स्वरः आगच्छति अतः उ स्थाने व भवति तथा शब्दरूपं भवति गच्छत्वेकः। भू धन
आदि। हु अंतिम वर्ण उ आदि प्रथमा वर्ण आ। उ अस्य अग्रे भिन्नः स्वरः आ आगच्छति, अतः उ स्थाने व भवति। तथा वकारेण सह आ मिलति, तथा शब्दरूपं भवति भवादि। वधु धन आदि। वधुवन्तिम वर्णः उ आदि प्रथमा वर्णः आ, अतः शब्दरूपं वध्वादि। साधु धन इष्टम। साधुवन्तिम वर्णः उ इष्टम प्रथमा वर्णः इ। उ स्थाने व भवति, तथा वकारेण सह इ मिलति, तथा शब्दरूपं भवति साध्विष्टम। साधुधन आचरणम। साधु अंतिम वर्ण उ आचरणम प्रथमा वर्ण आ। उ धन आ वा भवति, तथा शब्दरूपं साध्वाचरणम। यदि ऋकारात् परे अस्मानः स्वरः भवति तर्हि ऋकारस्य स्थाने रकारः भवति, तथा सः अस्मानः स्वरः रकारेण सह मिलति। यथा ऋधन अ ऋकारात् अग्रे अ अस्मानः स्वरः अस्ति, अतः ऋकारस्य स्थाने र भवति, तथा रकारेण सह अस्मान स्वरः अ मिलति। अस्य उदाहरणं मातृधन अनुग्रहः। अग्रे अस्ति ऋधन आ ऋ अग्रे आ अस्मान स्वरः भवति, तर्हि ऋकारस्य स्थाने र भवति, तथा अस्मान स्वरः रकारेण सह मिलति, तथा रा संधि स्वरः भवति। अस्य उदाहरणं पितृधन आज्ञा। ऋधन ऐ ऋकारात् परे अस्मान स्वरः ऐ अस्ति, अतः ऋकारस्य स्थाने र भवति, तथा ऐ अस्मान स्वरः रकारेण सह मिलति, तथा रै संधि स्वरः भवति। अस्य उदाहरणं पितृधन ऐश्वर्यम्। मातृधन अनुग्रह। अंतिम स्वरः अस्ति रि, अनुग्रह प्रथमः स्वरः अ अस्ति, ऋकारात् परे अस्मान स्वरः अ अस्ति, अतः रि स्थाने र भवति, तथा ऋकारेण सह अस्मान स्वरः मिलति, तथा शब्दरूपं भवति मातरनुग्रह। मेलनेन मात्रानुग्रह। पितृधन आज्ञा। पितृ अंतिम स्वरः रि, आज्ञा प्रथमा स्वरः आ। रि इत्यस्य अग्रे भिन्नः स्वरः आ आगच्छति, अतः रि स्थाने र यण् भवति, अतः शब्दरूपं भवति पीतराज्ञा। मेलनेन पित्राज्ञा। पितृधन ऐश्वर्यम्। पीत ऋधन ऐश्वर्यम्। ऋकारस्य अग्रे ऐ अस्मान स्वरः अस्ति, अतः रि स्थाने र यण् भवति, तथा अस्मान स्वरः रकारेण सह मिलति। पितरैश्वर्यम्। मेलनेन पित्रैश्वर्यम्। पितृधन अर्थम। पितृ अत्र अंतिम स्वरः रि, अर्थम प्रथमः स्वरः अ। ऋकारात् अग्रे भिन्नः स्वरः अस्ति, अतः रि स्थाने र
यण् भवति तथा शब्दरूपं पित्रर्थम धात्रीधन अंशः धात्री अंतिम स्वरः रि अंशः प्रथमः स्वरः अ ऋकारात् अग्रे भिन्नः स्वरः अस्ति अतः ऋकारं र भवति तथा शब्दरूपं धात्र अंशः पितृधन अभिलाषः पितृ ऋकारात् अग्रे अस्मानः स्वरः अस्ति अतः ऋकारं र भवति तथा भिन्नः स्वरः ऋकारेण सह मिलति अतः पित्राभिलाषः पितृधन आदेशः पित्रादेशः शब्दरूपं भवति मातृधन आदेशः मातृ में अंतिम वर्ण री है और आदेश में पहला वर्ण आ है मातृ री से आगे भिन्न स्वर असमान स्वर आ रहा है इसलिए री के स्थान पर र यण हो जाएगा और र के साथ आ मिल जाएगा तथा शब्द रूप बनेगा मात्रादेशः पितृधन उपदेशः पितृ अंतिम वर्णः री अस्ति तथा उपदेशः प्रथमः वर्णः उ अस्ति ऋकारात् अग्रे अस्मान स्वरः अस्ति उ अतः ऋकारस्य स्थाने र यण् भवति तथा शब्दरूपं भवति पीतर उपदेशः मेलनेन पितृपदेशः यतः य व र कृते यण् इति संज्ञा भवति अतः अत्र यण् संधिः अस्ति इत्यादि इति धन आदि इति अंतिम वर्णः इ स्थाने अत्र य भवति यतोहि अग्रे आ अस्मान स्वरः अस्ति तथा मेलनेन इत्यादि स्वागतम संधि विच्छेदं भवति सुधन आगतम सु अंतिम वर्णः उ आगतम प्रथमा वर्णः आ उ उकारात् अग्रे अस्मानः स्वरः आगतम अतः उ स्थाने व भवति तथा शब्दरूपं भवति स्वागतम पित्रादेशः पितृधन आदेशः पितृ ऋकारात् अग्रे भिन्नः स्वरः अस्मानः स्वरः आगच्छति तथा ऋकारं र भवति तथा शब्दरूपं भवति पित्रादेशः धन्यवादः। प्रतिधन आगमनम्